श्रीचन्द्रमस्तोत्रम्। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतज्योतिर्दण्डधरो द्विबाहुः चन्द्रो अमृतात्मा वरदः शशाङ्कः श्रेयांसि मद्यं प्रदातु देवः। दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्यः मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधामयायतीकर्णः पोषयन्त्योषधीवनं सर्वानरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतज्योतिर्दण्डधरो द्विबाहुः चन्द्रो अमृतात्मा वरदः शशाङ्कः श्रेयांसि मद्यं प्रदातु देवः। दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्यः मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधामयायतीकर्णः पोषयन्त्योषधीवनं सर्वानरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतज्योतिर्दण्डधरो द्विबाहुः चन्द्रो अमृतात्मा वरदः शशाङ्कः श्रेयांसि मद्यं प्रदातु देवः। दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्यः मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधामयायतीकर्णः पोषयन्त्योषधीवनं सर्वानरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतज्योतिर्दण्डधरो द्विबाहुः चन्द्रो अमृतात्मा वरदः शशाङ्कः श्रेयांसि मद्यं प्रदातु देवः। दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्यः मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधामयायतीकर्णः पोषयन्त्योषधीवनं सर्वानरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतज्योतिर्दण्डधरो द्विबाहुः चन्द्रो अमृतात्मा वरदः शशाङ्कः श्रेयांसि मद्यं प्रदातु देवः। दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्यः मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधामयायतीकर्णः पोषयन्त्योषधीवनं सर्वानरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतज्योतिर्दण्डधरो द्विबाहुः चन्द्रो अमृतात्मा वरदः शशाङ्कः श्रेयांसि मद्यं प्रदातु देवः। दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्यः मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधामयायतीकर्णः पोषयन्त्योषधीवनं सर्वानरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च
रोहिणी प्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः श्वेताम्बरः श्वेतवपुः किरीटी श्वेतज्योतिर्दण्डधरो द्विबाहुः चन्द्रो अमृतात्मा वरदः शुशाङ्कः श्रेयांसि मद्यं प्रदातु देवः दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्यः मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामयायतीकर्णः पोषयन्त्योषधीवनं सर्वानरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः श्वेताम्बरः श्वेतवपुः किरीटी श्वेतज्योतिर्दण्डधरो द्विबाहुः चन्द्रो अमृतात्मा वरदः शुशाङ्कः श्रेयांसि मद्यं प्रदातु देवः दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्यः मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामयायतीकर्णः पोषयन्त्योषधीवनं सर्वानरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः श्वेताम्बरः श्वेतवपुः किरीटी श्वेतज्योतिर्दण्डधरो द्विबाहुः चन्द्रो अमृतात्मा वरदः शुशाङ्कः श्रेयांसि मद्यं प्रदातु देवः दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्यः मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामयायतीकर्णः पोषयन्त्योषधीवनं सर्वानरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः श्वेताम्बरः श्वेतवपुः किरीटी श्वेतज्योतिर्दण्डधरो द्विबाहुः चन्द्रो अमृतात्मा वरदः शुशाङ्कः श्रेयांसि मद्यं प्रदातु देवः दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्यः मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामयायतीकर्णः पोषयन्त्योषधीवनं सर्वानरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः श्वेताम्बरः श्वेतवपुः किरीटी श्वेतज्योतिर्दण्डधरो द्विबाहुः चन्द्रो अमृतात्मा वरदः शुशाङ्कः श्रेयांसि मद्यं प्रदातु देवः दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्यः मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामयायतीकर्णः पोषयन्त्योषधीवनं सर्वानरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः श्वेताम्बरः श्वेतवपुः किरीटी श्वेतज्योतिर्दण्डधरो द्विबाहुः चन्द्रो अमृतात्मा वरदः शुशाङ्कः श्रेयांसि मद्यं प्रदातु देवः दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्यः मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामयायतीकर्णः पोषयन्त्योषधीवनं
सर्वानरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः श्वेताम्बरः श्वेतवपुः किरीटी श्वेतज्योतिर्दण्डधरो द्विबाहुः चन्द्रो अमृतात्मा वरदः शशाङ्कः श्रेयांसि मद्यं प्रदातु देवः दधिशङ्खतुषाराभं शिरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्यः मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामयायतीकर्णः पोषयन्त्योषधीवनं सर्वानरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः श्वेताम्बरः श्वेतवपुः किरीटी श्वेतज्योतिर्दण्डधरो द्विबाहुः चन्द्रो अमृतात्मा वरदः शशाङ्कः श्रेयांसि मद्यं प्रदातु देवः दधिशङ्खतुषाराभं शिरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्यः मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामयायतीकर्णः पोषयन्त्योषधीवनं सर्वानरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः श्वेताम्बरः श्वेतवपुः किरीटी श्वेतज्योतिर्दण्डधरो द्विबाहुः चन्द्रो अमृतात्मा वरदः शशाङ्कः श्रेयांसि मद्यं प्रदातु देवः दधिशङ्खतुषाराभं शिरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्यः मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामयायतीकर्णः पोषयन्त्योषधीवनं सर्वानरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः श्वेताम्बरः श्वेतवपुः किरीटी श्वेतज्योतिर्दण्डधरो द्विबाहुः चन्द्रो अमृतात्मा वरदः शशाङ्कः श्रेयांसि मद्यं प्रदातु देवः दधिशङ्खतुषाराभं शिरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्यः मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामयायतीकर्णः पोषयन्त्योषधीवनं सर्वानरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः श्वेताम्बरः श्वेतवपुः किरीटी श्वेतज्योतिर्दण्डधरो द्विबाहुः चन्द्रो अमृतात्मा वरदः शशाङ्कः श्रेयांसि मद्यं प्रदातु देवः दधिशङ्खतुषाराभं शिरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्यः मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामयायतीकर्णः पोषयन्त्योषधीवनं सर्वानरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः श्वेताम्बरः श्वेतवपुः किरीटी श्वेतज्योतिर्दण्डधरो द्विबाहुः चन्द्रो अमृतात्मा वरदः शशाङ्कः श्रेयांसि मद्यं प्रदातु देवः दधिशङ्खतुषाराभं शिरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्यः मुकुटावासः बालचन्द्र नमोऽस्तु ते
सुधामयायतीकर्णः पोषयन्त्योषधीवनं सर्वानरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः श्वेताम्बरः श्वेतवपुः किरीटी श्वेतज्योतिर्दण्डधरो द्विबाहुः चन्द्रो अमृतात्मा वरदः शशाङ्कः श्रेयांसि मद्यं प्रदातु देवः दधिशङ्खतुषाराभं शिरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्यः मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामयायतीकर्णः पोषयन्त्योषधीवनं सर्वानरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः श्वेताम्बरः श्वेतवपुः किरीटी श्वेतज्योतिर्दण्डधरो द्विबाहुः चन्द्रो अमृतात्मा वरदः शशाङ्कः श्रेयांसि मद्यं प्रदातु देवः दधिशङ्खतुषाराभं शिरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्यः मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामयायतीकर्णः पोषयन्त्योषधीवनं सर्वानरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः श्वेताम्बरः श्वेतवपुः किरीटी श्वेतज्योतिर्दण्डधरो द्विबाहुः चन्द्रो अमृतात्मा वरदः शशाङ्कः श्रेयांसि मद्यं प्रदातु देवः दधिशङ्खतुषाराभं शिरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्यः मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामयायतीकर्णः पोषयन्त्योषधीवनं सर्वानरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः इति श्री चन्द्रमस्तोत्रम् श्री चन्द्रदेवार्पणमस्तु। ओम चन्द्रदेवाय नमः।